नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दायिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। अस्य निःश्रुतं वेदाः यो वेदेभ्योऽखिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। संकल्पितायां चाल्यमानायां वेदार्थव्याख्यानमालायां वेदस्य अध्ययनम् अवश्यं कर्तव्यम् इति विचारः चिन्तनीयः। तावत्पर्यन्तम् अस्माभिः चिन्तितमिति मन्ये। मन्त्रस्वरूपं मन्त्रलक्षणं ब्राह्मणलक्षणं च दृष्टं तत्र याज्ञिकानां समाख्यानादेव मन्त्रः अवगन्तव्यः, मन्त्रभिन्नं ब्राह्मणम् इत्येव लक्षणमेष्टव्यम् चिन्तितं। तावदापि अयं मन्त्रः ऋग्मन्त्रः इदम् इति कथम् अवगन्तव्यम् इति चेत् छन्दोबद्धः तेषां मन्त्रत्रैविध्यमपि चिन्तितं खलु अस्माभिः। मन्त्रावान्तरविशेषाश्च तस्मिन्नेव पादे इत्थं विचारितः इति ग्रन्थः चिन्तितः वा चिन्तनीयः। श्रूयते वा मम शब्दः? आं महोदय श्रूयते। मन्त्रभेदोऽपि चिन्तितः वा चिन्तनीयः? हे बुद्धि मंत्रम में गोपाय यमशेस्ते विदा विदुर्विधि यः ग्रन्थभागः अस्ति सः प्राज्ञया प्रतिपादितो वा किमर्थः आरम्भणीयम्? ततः एव भविष्यति महोदय। तदेव हे बुद्धि मंत्रम् इत्यतः अतः मन्त्रविन्दुमेव ब्राह्मणस्य लक्षणं। तत्र इतिहासपुराणादीनाम् इतिहासपुराणादि भेदः अस्ति खलु। वेदे इति आपत्तिः कृता, तस्य
इतिहासशब्देनापि ब्राह्मणस्यैव अवान्तरभेदाः आप्नायन्ते इति उक्तम्। अस्तु, अयं मन्त्रः मन्त्रस्य प्रभेदाः कथं सन्ति इति विचारे नर्क्साम यजुषां लक्ष्मसाङ्कर्यादिति शङ्किते पादश्च गीति प्रसृष्टपाठ इत्यस्त्वसङ्करः। मन्त्रस्य लक्षणं नाम इयं ऋक् इदं यजुः इदं साम इति कथं ज्ञायते, तत्र साङ्कर्यं भवति। यतोहि यः मन्त्रः ऋग्वेदे अस्ति स एव मन्त्रः यजुर्वेदेऽपि अस्ति चेत् तस्य ऋक्त्वं भवति यजुष्त्वम्। एवं यः मन्त्रः ऋग्वेदे अस्ति स एव पुनः सामवेदे गीयते चेत् तस्य ऋक्त्वं सामत्वं साङ्कर्यमस्ति खलु इति आशङ्कायां प्राप्तायां प्रथमपादेन आशङ्का न ऋक्साम यजुषां लक्ष्म ऋचः यजुषां साम्नः वा लक्ष्म लक्षणं चिह्नं विच्छिन्न भवति बलिभति साङ्कर्यदोषग्रस्तत्वात् इति शङ्किते पादः गीतिः प्रश्रेष्ठपाठः इत्यस्तु इति लक्षणमस्ति लक्ष्मणमस्ति स च असङ्करः, तत्र साङ्कर्यदोषो न भवति। इदमाम्नायते अहे बुद्धिमन्त्रं मे गोपाय यं ऋषयस्त्रैविदा विदुः ऋचः सामानि यजुंषि इति। त्रीन् वेदान् विदन्ति इति त्रिविदः। प्रत्ययस्य त्रीन् वेदान् विदन्ति इति त्रिविदः। त्रिविधां सम्बन्धिनः अध्येतारः त्रैविदाः। त्रिविधः अध्येतारः त्रिविधां सम्बन्धिनः अध्येतारः त्रैविदाः। केच यं मन्त्रभागं मृगादिरूपेण त्रिविधम् आहुः तं गोपाय। यं ऋषयः त्रैविदाः विदुः, त्रैविदाः ऋषयः यं मन्त्रं विदुः तं गोपाय, तं मन्त्रं गोपाय इति योजना। तत्र त्रिविधानां ऋक्साम यजुषां व्यवस्थितं लक्षणं नास्ति। कुतः? साङ्कर्यस्य दुष्परिहारत्वात्। अध्यापकप्रसिद्धेषु ऋग्वेदादिषु पठितः मन्त्रः इति लक्षणं वक्तव्यम्। तच्च सङ्कीर्णं। कथं सङ्कीर्णत्वम्? देवो सवितोत्पुनात्मच्छिद्रेण पवित्रेण सूर्यस्य रश्मिभिः इति यजुर्वेदे मन्त्रः अस्ति। ऋग्वेदेऽपि ब्राह्मणभागे अयं मन्त्रः पठितः। तैत्तरीयसंहितायां प्रथमकाण्डे प्रथमप्रश्ने पञ्चमे अनुवाके अयं मन्त्रः अस्ति। इत्ययं मन्त्रः यजुर्वेदे सम्प्रतिपन्न यजुषां मध्ये पठितः। यजुर्वेदे अस्ति यजुष्त्वञ्च येषां मन्त्राणाम् अस्ति तेषां मन्त्राणां मध्ये अयं पठितः। स्वतः यजुर्वेदे विद्यमानत्वात् यजुर्मध्यगतत्वाच्च अस्यापि यजुष्टुमेव न्याय्यम्। किन्तु न च तस्य यजुष्टुम् अस्ति। यजुर्वेदे विद्यमानस्यापि तस्य यजुष्टुम् नास्ति इति वदन्ति। किमर्थम्? तद् ब्राह्मणे सावित्र्यर्चा, सावित्र्या ऋचा, सविता देवता अस्याः इति सावित्री इति। सावित्र्या ऋचा प्रोक्षति इति सावित्र्या ऋचा तत्कर्म कर्तव्यम् इति उच्यते। इयम् अस्य मन्त्रस्य देवता
सा सविता तत् सम्यक् अस्ति किन्तु तावदापि इयं ऋक् कथं सम्पन्नम् यजुर्वेदे अस्ति चेत् यजुष्टं किल तस्य वर्णनीयं किन्तु सावित्र्या ऋचा इति ब्राह्मणे एव उक्तम् अतः यजुर्वेदे पठितस्य मंत्रस्य ऋत्वं यजुर्वेदे एव अस्ति प्रमाणमपि सावित्र्या ऋचा इति ऋत्वेन व्यवहृत्वा एवं यजुर्वेदे एतत् सामगायन्नास्ते इति प्रतिज्ञाय किञ्चित् साम यजुर्वेदे गीतम् अहमस्मि प्रथमजागृतस्य पूर्वं देवेभ्यो अमृतस्य नाम यो मा ददाति स हि देव मां अहमन्नमन्न वदन्तुमास्मि इति सामवेदवत् नाम तैरेव मा भावि इत्यादिकं वर्णयोः विश्लेषेण उच्चारणं सामवेदे भवति तथा उच्चारणं यजुर्वेदे पठितम् एतत्सामगायन्नास्ति तैत्तरीय आरण्यके यजुर्वेदे सामगीतं वस्तुतः यजुर्वेदे चेत् सामनस्य अर्थम् इति यजुर्वेदे वैदिकक्लेशः इति नास्ति अक्षितमसि अच्युतमसि प्राणसंसितमसि इति त्रीणि यजूंषि सामवेदे समाम्नाति तर्हि सामवेदे चेत् सर्वं ज्ञेयं स्यात् इति चेत् तथा नास्ति अत्र गानं किमपि नास्ति अक्षितमसि अच्युतमसि प्राणसंसितमसि इति यथास्थितम् उच्चारणम् इति यजुः सामवेदे पठितमस्ति त्रीणि यजूंषि सामवेदे समाम्नातानि अतः यजुर्वेदे पठितस्य मन्त्रस्य ऋत्वमस्ति यजुर्वेदे सामगीयते सामवेदे यजुः पठितमस्ति तर्हि ऋग्वेदस्य तु क्लेशः नास्ति वा इति चेत् सामवेदे येषां गानं भवति तत्र आधारभूतस्य ऋत्वव्यवहारः अस्ति तथा गीयमानस्य साम्नः आश्रयभूताः ऋचः सामवेदे समाम्नायन्ते सामवेदे समाम्नायन्ते नाम अविद्यमानतया इति न किन्तु तेपि इयं ऋक् इत्येव वर्णयन्ति अस्मिन् मन्त्रे सामगीयते इति न इदं साम इयं ऋक् इत्येव तेषां सामगानामपि व्यवहारः अस्ति अतः सामवेदे ऋग्वेदः अस्ति यजुर्वेदे ऋग्वेदः अस्ति यजुर्वेदे सामवेदः अस्ति इत्यतः तर्हि कथं तत्र यजुष्टं सामत्वादिकं लक्षणं भवितुमर्हति साङ्कर्यदोषयुक्तत्वात् तेषां लक्षणं न किञ्चित् भवितुमर्हति इति आशङ्कायां तस्मात् नास्ति लक्षणम् इति चेत् न पादादीनाम् असङ्कीर्णलक्षणत्वात् पादः गीतिः प्रस्पष्टपाठः इति यानि लक्षणानि तानि तेषां लक्षणानाम् असङ्कीर्णलक्षणत्वात् तथा च पादेन अर्थेन च उपेताः दत्तबद्धाः उपेताः दत्तबद्धाः मन्त्राः ऋचः यत्र पादव्यवस्था अस्ति अर्थोपि अस्ति अर्थोपेदम् अर्थः सर्वत्र अस्ति एव किन्तु पादेन अर्थेन च उपेताः नाम अर्थोपेतः पादः यतोहि पादव्यवस्थायाः निर्णयः एव तथा क्रियते यत्र अर्थः समाप्यते समाप्तो पादः इति व्यवहारात् यस्मिन् पादे अक्षरसङ्ख्यापि सम्पन्ना भवति अर्थोपि तत्र समाप्यते तादृशः यः पादः तैः चतुर्भिः त्रिभिः वा यथा नवभिः पादैः वा नाम अधिकारिकतया
नवभिः पादैः उपेता वा ऋक् भवति पादेन अर्थेन च उपेताः वृत्तबद्धाः मन्त्रः ऋचः वृत्तादिकम् अस्ति अतः एव यथा षष्ठाक्षरस्य कृतिः क्रियते षष्ठं च अष्टाक्षरे इति अष्टाक्षरपादः भवति तत्र षष्ठस्य अक्षरस्य वस्तुतः ह्रस्वान्तस्य कृतिः क्रियते वृत्तव्यवस्था सम्पादनात् भवति चेत् भवाति दीर्घकृतस्य अच्छा चेत् अच्छा इति दीर्घः कृतिः इति चिन्तनस्य एवं पादेन अर्थेन च उपेताः वृत्तबद्धाः मन्त्रः ऋचः अतः तुं नाम इदमेव गीतिरूपाः मन्त्राः सामान्ये गानं यत्र भवति तानि सामान्ये वृत्तगीतिवर्जितत्वेन प्रश्लिष्टपठिताः मन्त्राः यजुषी अतः यजुर्वेदेऽपि कस्यचित् मन्त्रस्य चत्वारः पादाः सन्ति चेत् सः ऋगेव भवति पादव्यवस्था अस्ति इति हेतोः ऋग्वेदे विपरीततया न भवति ऋग्वेदे ऋचः एव नाम ऋत्वं ऋग्बाहुल्यादेव ऋत्वं नाम बाहुल्य नाम क्वचित् विचारः इति न प्रैषाद्यध्यायेषु नाम संहिता ब्राह्मणयोः नाम मन्त्रब्राह्मणयोः इति यत्र उच्यते तत्र न भवति ब्राह्मणेषु भवति किन्तु ब्राह्मणस्य तु मन्त्रत्वं तु नास्ति तैः एव उच्यते अतः तत्र छन्दोव्यवस्था नापेक्षते प्रैषपाठः यत्र अस्ति तत्र छन्दोव्यवस्था न स्यात् तत्र प्रश्रेष्ठपाठः भवेत् मन्त्रभागे तु प्रश्रेष्ठपाठः क्वापि नास्ति श्रोत्राणि वृत्तबद्धाः मन्त्राः एव सन्ति यजुर्वेदे तु उभयमस्ति क्वचित् प्रश्रेष्ठपाठः अस्ति क्वचित् मन्त्रपाठः अस्ति तत्र लक्षणानुरोधेन दृष्टम् अतः यजुर्वेदेऽपि ऋचः भवन्ति यत्र मन्त्रः वृत्तबद्धः अस्ति तदेतत् त्रैविध्यं जैमिनिना सूत्रत्रयेण लक्षितं तेषां ऋक् यत्र अर्थवशेन पादव्यवस्था यत्र अर्थवशेन पादव्यवस्था सा ऋक् गीतिषु सामाख्या शेषे यजुःशब्दः अतः पादः गीतिः प्रसृष्टपाठः इति ऋक् साम यजुषां लक्षणं साङ्कर्यदोषरहितं भवति अतः तैर्लक्षणैः ज्ञातुं शक्यते का ऋक् किं साम किं यजुः इति तेषां च एवं त्रैविध्यमापन्नानां वेदानां सर्वेषाम् अन्यतमस्य वा स्वप्रज्ञानुसारेण अध्ययनम् उपनीतेन कर्तव्यम् एवं त्रैविध्यमापन्नस्य वेद भागस्य त्रयोऽपि भागाः ऋग्भागः यजुर्भागः सामभागः इति सर्वेषां वेदानाम् अध्ययनं कर्तव्यम् तावती शक्तिः नास्ति प्रज्ञा नास्ति कालोऽपि नास्ति चेत् अन्यतमस्य वा स्वप्रज्ञानुसारेण अध्ययनम् उपनीतेन कर्तव्यम् अस्माकं भारते तु आसन् चतुर्वेदिनः त्रिवेदिनः द्विवेदिनः इत्यत्र इदानीमपि श्रूयमाणानि उपनामान्येव प्रमाणभूतानि भवन्ति चतुर्वेदी त्रिवेदी चेत् तद्वंशीयाः पूर्वजाः त्रिविधाः आसन् त्रिविधः आसन् अतः एव तत् अन्वर्थत्वेन नाम सम्पन्नम् उपनामत्वेन सम्पन्नम्
इति निश्चेतुं शक्नुमः। सम्प्रत्यपि उपलभ्यन्ते नाम महत्त्वम् इति न, भागः क्वचित् न्यूनः भवति तद्वशात्। नाम किमस्ति, ऋग्वेदस्य अथर्ववेदस्य च अध्येतारः, ऋग्वेद अथर्ववेदयोः अध्येतारः बहवः सन्ति द्विवेदिनः। शुक्लयजुर्वेदस्य एवं मैत्रायणीशाखायाः यजुर्वेदस्य च अध्येतारः सन्ति बहवः द्विवेदिनः। ऋग्वेदं जैमिनि सामवेदम् अथर्ववेदं च अधीत्य विराजन्ते बहवः जनाः। सर्वस्यापि दार्ढ्यं न भवति, एकस्य भागस्य दार्ढ्यं भवति, इतरत्तु अभ्यासेन साधयन्ति। अतः सर्वेषां वेदानाम् अध्ययनं कर्तव्यम्, अथवा अन्यतमस्य वा स्वप्रज्ञानुसारेण अध्ययनं त्वनीतेन अवश्यं कर्तव्यम्। तथा च याज्ञवल्क्यः स्मरति, वेदान् अधीत्य वेदौ वा वेदं वापि यथा कर्तव्यम्। वेदान् पठेत्, वेदान् अधीत। सर्वेषां त्रयाणां वेदानाम् अध्ययनं सम्भवे वेदौ वा द्वयोर्वेदयोः, अथवा एकं वेदं, वेदं वापि यथाक्रमम् इति। तत्रापि कश्चन विशेषः वक्तव्यः भवति। सर्वेषां वेदानाम् अध्ययनं कर्तव्यम् इति विहितमिति चेदपि एकस्मिन् वेदे शाखाद्वयाध्ययनं न कर्तव्यम् इति श्रूयते। एकविंशतिदा बाहुपुरुषं ऋग्वेदः अस्ति इति चेत् सर्वेषां वेदानाम् अध्ययनं कर्तव्यत्वेन चोदितमिति चेत् तर्हि सर्वे ऋग्वेदाः मया अध्येतव्याः इति न कर्तव्यः। ऋग्वेदे यान् काञ्चन एकां शाखां पठेत्। सम्प्रति तु ऋग्वेदे तु एकविंशतिदा इत्यत्र एकं नष्टं, द्विधा विभक्तं। तत्रापि सुप्रसिद्धतया शाकलशाखा अस्ति। महाभारतम् अस्ति सा शाखा, भाष्करशाखा अस्ति इति ऐतिह्यं। क्वचित् उत्तरभारते अस्ति इति वयम् अद्यापि शृण्वन्तः स्मः, किन्तु न प्रत्यक्षीकृता सा शाखा। शाङ्खायनशाखा अस्ति, तदध्येतॄणां ब्राह्मणानां समाजोऽपि कश्चित् अस्ति इति श्रुतं, किन्तु मन्त्रभेदः अधिकतया नास्ति। अतः द्वेधा सम्प्रति ऋग्वेदः अस्ति इति श्रूयते, स्मर्यते। एवं यजुर्वेदस्य तावत् कृष्णयजुर्वेदः, शुक्लयजुर्वेदः, तत्र तैत्तिरीयशाखा मैत्रायणीशाखा इति अपरा अस्ति। शुक्ले तु काण्वशाखा माध्यन्दिनीशाखा इत्यस्ति। आसु यस्या कस्याचित् एकस्याः अध्ययनं कर्तव्यम्। अतः कश्चित् तैत्तिरीयशाखाम् अधीत्य पुनः शुक्लयजुर्वेदाध्ययनमपि न कुर्यात्, यतोपि तस्यापि यजुष्टमेव अस्ति इति हेतुः। शाखान्तराध्ययनं निषिद्धमिति हेतुः। यतोहि उक्तः एव अर्थः भवति, उक्तार्थत्वात् पुनस्तत्र श्रमो न कर्तव्यः इत्यतः बहुधा विभक्तस्य ऋग्वेदस्य एका शाखा पठनीया। एवं यजुर्वेदे एका शाखा, सामवेदे एका शाखा इति सम्पन्नो भवेत् इति उच्यते। एकस्मिन्नेव वेदे शाखाद्वयस्य अध्ययनं न कर्तव्यम् इति करोति चेत् अन्यतरां शाखां गोकर्णे त्यजेत्, तया न जीवेत् इति अस्ति। सम्प्रति तु एकवेदपक्षः एव बहुत्र अस्ति। वयं तु मन्दबुद्धेः सर्वत्र स्मः, त्रयाणां वेदानाम् अध्ययने सामर्थ्यं अस्ति इत्यतः एकवेदपक्षः। एकवेदपक्षे पितृपितामहादि परम्परा प्राप्तः एव वेदः अध्येतव्यः।
एको वेदः इति चेत् यः कश्चित् अन्यत् महावेदः इति न पितृपितामहादि परम्पराप्राप्तः एव वेदः अध्येतव्यः सूत्रानुबन्धेन वेदस्य अध्ययनक्रमः अस्ति ये आश्रमायण सूत्रानुवर्तिनः ते ऋग्वेदः मम सूत्रं विविधं भवेत् चेदपि अस्य वेदस्य अध्ययनं गृह्यम् एतत् सूत्रोक्तविधिना आचरणीयं गृह्यं श्रौतं च इति रीत्या काचित् व्यवस्था कृता अस्ति अत्र ऋग्वेदिना गृह्यकर्म आश्रयणोक्तविधिना भवति तदनुसारित्वात् एवं तैत्तिरीयाणाम् आपस्तम्भसूत्रमस्ति बोधायनसूत्रमस्ति भारद्वाजसूत्रमस्ति भारद्वाजसूत्रमस्ति एवं पारस्करगृह्यसूत्रम् इति शुक्लयजुर्वेदिनामस्ति इति बहुधा वेदाः सन्ति अतः हेतोः एकवेदपक्षे पितृपितामहादिपरम्परया यः वेदः प्राप्तः सः वेदः अध्येतव्यः इत्यभिप्रेत्य स्वाध्यायोऽध्येतव्यः इति स्वशब्दः अनुक्तः स्वस्य अध्यायः स्वाध्यायः इति स्वशब्दः अतएव अर्थः स्वाध्यायः आरोध्यते स्वशाखाध्ययनम् आदौ कार्यम् इत्युच्यते तच्च अध्ययनं न काम्यं किन्तु नित्यम् येषाम् अध्ययने इच्छा भवति तैरध्येतव्यमिति नास्ति सर्वैरपि अध्ययनं कर्तव्यं तच्च अध्ययनं न काम्यं किन्तु नित्यम् अत एव पुरुषार्थानुशासने सूचितं वेदस्य अध्ययनं नित्यम् अनध्ययने पाता वेदाध्ययनं तु नित्यम् नित्यत्वेन कर्तव्यम् अनध्ययने अकरणे पातात् पतनं भवति इति हेतुः को पतितो भवति चेत् पातिथ्यं च एवम् आम्नायते अपहतपाप्मा स्वाध्यायः देवपवित्रं वा एतत्तं योनोत्सृजति अभागो वाचि भवत्यभागे अभागो नाके तदेषाभ्युक्ता यस्तित्याज सचविदं सखायं यस्तित्याज सखिविदं सखायं न तस्य वाचिपि भागोऽस्ति यदि शृणोत्यलागं शृणोति न हि प्रवेदास्मिन्नस्य बुद्धा अपहतः पाप्मा येन सः अपहतपाप्मा स्वाध्यायः स्वाध्याय अध्ययनेन पापक्षयो भवति तादृशस्वाध्यायः देवपवित्रं वा एतत् देवानामपि पवित्रं पावनकर्तृ तादृशम् एतत् देवपवित्रं यः अनुत्सृजति उत्सृजति अध्ययनं न करोति त्यजति सः अभागो वाची वाची यत् माङ्गल्यं सौभाग्यं तदस्य नास्ति तस्मिन् वाची अस्य भागो नास्ति इति हेतोः अभागो वाची अभागो नाके नाके स्वर्गे अस्य स्थलं नास्ति अभागो नाके तत् कथं ज्ञायते नाम किं भवता किमपि उच्यते प्रमाणमस्ति वा चेत् तत्र मन्त्रः एव प्रमाणं यस्तित्याज सखिविदं सखायम् इति मन्त्रः यः पुरुषः सखिविदं सखायं तित्याज तत्याज इत्यत्र इत्थं तित्याज इति अध्येतारं पुरुषं तदीय प्रयासाभिज्ञानेन सखिवत् पालयति इति सखिवित् वेदः वेदः सखिवित् शब्देन उच्यते यथा सखा सखिनं पालयति
मित्रं पालयति तद्वत् वेदः अस्मान् पालयति इत्यतः सखिवत् विज्ञायते इति सखिविद् वेदः तादृशं सखिविदं सखायं वेदं यस्तित्याज अध्ययनमकृत्वा त्यजति बहुद्रव्यप्रयाससाध्य क्रतुयज्ञफलस्य अध्ययनमात्रेण सम्पादनं तत्पालनं वेदेन सखिवत्पालनं कीदृशं भवति इति चेत् क्रतुफलम् आप्तव्यमिति चेत् किं कर्तव्यं क्रतोः अनुष्ठानं कर्तव्यम् क्रतोरनुष्ठानं चेत् तत्र बहुद्रव्यसाध्यं यागशाला निर्मेय ऋत्विजां दक्षिणा तेषां बहुमानकरणार्थं सम्मानार्थं धनं सम्पादनीयं क्रतौ या देवताः यष्टव्याः तासां योग्यं पशुः संहाराद्यानेन कर्तव्यम् इति बहु द्रव्यमपेक्षते बहु द्रव्यं बहु प्रयासश्च अपेक्षते बहवः जनाः तत्र कार्यं कुर्युः पञ्चदिनसाध्यस्य यज्ञस्य अनुष्ठानार्थं न्यूनान्न्यूनं मासत्रयपर्यन्तं बहुभिः श्रमः कर्तव्यः आरम्भात् प्राक् आरम्भे अहोरात्रं ऋत्विजः श्रमं कुर्वन्ति इति बहुद्रव्य बहुप्रयाससाध्यः यः क्रतुः तादृशस्य क्रतोः यत्फलं तत्फलं तादृशक्रतुप्रतिपादकग्रन्थ अध्ययनेन लभ्यते यो अश्वमेधेन यजते यौ चैनमेवं वेद चेत् अश्वमेध यागसाध्यमित्फलं तत् ज्ञानेन भवति इति चेत् कीदृशं पालनं सखिवदिति वक्तव्यं किं बहुद्रव्यप्रयाससाध्य क्रतुफलस्य अध्ययनमात्रेण सम्पादनं तत्पालनम् तदपि उच्यते भवता उच्यते वस्तुतः क्रतुफलावाप्तिः अध्ययनमात्रेण भवति वा चेत् भवति यं यं क्रतुमधीते तेन तेन अस्य इष्टं भवति अग्नेर्वायोः आदित्यस्य सायुज्यं गच्छति यं यं क्रतुम् अनुतिष्ठति इति न अनुष्ठानात् फलं जायते इति वेदः बोधयति किन्तु तादृशक्रतुं यः अधीते क्रतुबोधकं तत्रभागं यः अधीते यं यं क्रतुम् अधीते तेन तेन क्रतुना इष्टं फलं यद्भवति इष्टे सति यागसमाप्तौ यत्फलं तत्फलम् अस्य अध्ययनमात्रेण भवति तेन तेन अस्य इष्टं भवति अग्नेः वायोः आदित्यस्य सायुज्यं गच्छति अध्ययनस्य फलत्वेन वर्णितं यद्यपि इदं सामान्यतः अध्ययनफलम् इति न यद्यप्येतत् ब्रह्मयज्ञस्वाध्यायफलम् ब्रह्मयज्ञस्वाध्यायः नाम ब्रह्मयज्ञाख्यः अहरः कर्तव्यः अनुष्ठानविशेषः पञ्चयज्ञेषु अन्यतमः प्रतिदिनं ब्रह्मयज्ञकरणेन ऋषीणां मुक्तिः भवति तत्र ऋग्वेदस्य अध्ययने यजुर्वेदस्य अध्ययने क्रतुभागस्य अध्ययने अस्ति फलावाप्तिः इति ब्रह्मयज्ञाख्यः यः आह्निकर्मविशेषः तस्य फलत्वेन इदम् उक्तं तथापि अन्यत्रापि इदं भवत्येव यद्यप्येतत् ब्रह्मयज्ञस्वाध्यायफलं तथापि ग्रहणार्थाध्ययनमन्तरेण ब्रह्मयज्ञ असम्भवात् तदीयफलमपि सम्पद्यते आदौ सः मन्त्रग्रहणार्थं पठति पठित्वा तदनन्तरं प्रतिदिनम् आवर्तयति तत्र भोजनात् प्राक् शुचौ देशे आचमनादि कृत्वा पठति
सः ब्रह्मयज्ञः इत्युच्यते। ग्रहणार्थम् अध्ययनम् अकृत्वा ब्रह्मयज्ञं कर्तुं न शक्नोति इत्यतः ग्रहणार्थम् यदध्ययनं तस्यापि इदं फलं भवत्येव, यागफलावाप्तिः इति उक्तं, तत् युज्यते एव। यज्ञं कर्तुमधीते तेन तेन यद्यप्येतत् ब्रह्मयज्ञस्वाध्यायफलं तथापि ग्रहणार्थाध्ययनं कण्ठस्थीकरणार्थं यदध्ययनं तस्यापि तद्विना तादृशाध्ययनं विना ब्रह्मयज्ञ असम्भवात् तदीयफलमपि सम्पद्यते। तादृशक्रतुफलप्रदं वेदं सखिविदं वेदरूपं सखायं यः पुमान् अध्ययनम् अकृत्वा परित्यजति तस्य वाच्यपि भाग्यं नास्ति। वाग्रूपं सौभाग्यं तस्य अस्ति इत्येव वक्तुं न शक्यते। यतोहि वाग्रूपः वेदः, नाम वेदः कर्माणि विधत्ते अस्मदुद्देशेन इदं कर्तव्यमिति। तत् करणं सर्वैः क्रियते वा अध्येतृभिः इति तत् दूरे। यः इच्छावान् यः शक्तः सः करोति, यस्तु अशक्तः अध्ययनं करोति सः तस्य वाग्रूपं वा सौभाग्यमस्ति, तद् अनुष्ठानं न क्रियते चेदपि तद्बोधकं मन्त्रं पठति, यस्तु अध्ययनं न करोति तस्य वाक्फलमपि नास्ति। तस्य वाच्यपि भाग्यं नास्ति, फले भाग्यं नास्ति इति किमु वक्तव्यम्? अतः सकलदेवतानां धर्मस्य परब्रह्मतत्त्वस्य च प्रतिपादकं वेदम् अनुच्चार्य परनिन्दा अनृतकलह हेतुं लौकिकीं वार्तां सर्वत्र उच्चारयतः स्पष्ट एव वाचि भाग्य भवति। लौकिकीं वार्ता या अस्ति सा सर्वदा नित्या इति न, किन्तु लौकिक्यां वार्तायां प्रायेण किं भवति? परनिन्दा अनृतं कलहहेतुः। ईदृशीं लौकिकीं वार्तामेव सर्वत्र यः उच्चारयति तस्य वाचिसौभाग्यं नास्ति। अत एव आम्नायते नानुध्यायात् बहून् शब्दान् वाचो विग्लापनं हि तद्। न अनुध्यायात् बहून् शब्दान् विस्तृतान् वेदशब्दान् यः न ध्यायति तस्य वाचः विग्लापनं हि तत् इति। यद्यप्यसौ काव्यनाटकादिकं शृणोति तथापि निरर्थकमेव तच्छ्रवणम्। वेदं न पठति चेदपि अन्यत्र श्रवणं करोति चेत् काव्यनाटकादिषु परिश्रमः अस्ति चेदपि तेन फलं न जायते, निरर्थकमेव तच्छ्रवणम्। तेन सुकृतमार्गज्ञान अभावात् वेदस्य श्रवणे, वेदस्य पठने, वेदार्थश्रवणेन सुकृतमार्गज्ञानं भवति, काव्यादिपठनेन तन्न जायते। स्मृतिरपि तत्र प्रमाणतया अस्ति। योऽनधीत्य द्विजो वेदान् अन्यत्र कुरुते श्रमं स जीवन्नेव शूद्रत्वम् आशु गच्छति सान्वयः। वेदाध्ययन अनन्तरं श्रमः कर्तव्यः, स विहितः तदर्थज्ञानार्थं। तत्रापि निन्दा अस्ति। यथा वेदस्य अध्ययनं यो न करोति तत्र निन्दा, एवं वेदस्य अध्ययनमेव यः करोति तत्रापि निन्दा अस्ति। स्थाणुलयं भागवतात् किलाभूत् इत्यादि। अतः अर्थज्ञानार्थं यत्नः कर्तव्यः। तत्र न केवलम् अर्थज्ञानार्थं यत्नः, सः निन्द्यः वेद अनध्ययनात्। न केवलं वेद अध्ययनम् अर्थ अपरिज्ञानात् इति उभयतः निन्दा अस्ति। तत्र आदौ अर्थज्ञानार्थं प्राक् अध्ययनं कर्तव्यम्। अध्ययने कृते तदनन्तरम् अर्थज्ञानस्य अकरणे दोषः। अध्ययनमेव नारब्धं चेत् तत्रैव दोषः। अतः यः द्विजः अनधीत्य वेदान् अनधीत्य अन्यत्र कुरुते श्रमं सः जीवन्नेव शूद्रत्वम् आशु गच्छति सान्वयः। एवम् अन्यान्यपि बहूनि वचनानि अन्यत्र उदाहर्तव्यानि। अतः त्रैविध्यमापन्नस्य वेदभागस्य अध्ययनं सर्वैरपि कर्तव्यम्।
इति बोधे तत्र त्रयो वेदाः पठनीयाः शक्तौ द्वौ वेदौ तत्रापि शक्तौ एको वा वेदः पठनीयः इति वेदाध्ययनस्य प्रशंसा उक्ता। बहुधा श्रूयते अध्ययनं कर्तव्यम् इति। अस्य अध्ययनस्य फलं किम्? तादृशी आकाङ्क्षा सर्वेषां भवत्येव खलु। किमुद्दिश्य अस्माभिः अध्ययनं कर्तव्यम्? इति शङ्कायाः अपनोदनार्थम् अध्ययनफलविचारकविषये दृष्टं फलं वा उत अदृष्टं फलम् इति विचारमारभते भाष्यकारः। ननु अधीते वेदे पश्चात् अध्ययनविध्यर्थं ज्ञानम्। अध्ययनविध्यर्थज्ञानम् ज्ञाने सति पश्चात् अध्ययने प्रवृत्तिः इति अन्योन्याश्रयः। नाम स्वाध्यायोऽध्येतव्यः इति अध्ययनविधिः। अस्य अध्ययनविधेः अर्थज्ञानं कदा भवति? तदुक्तरीत्या आदौ अध्ययनं क्रियते, अक्षरग्रहणं क्रियते। अक्षरग्रहणानन्तरम् अर्थजिज्ञासा अस्ति। अर्थजिज्ञासायां वेदानाम् अर्थः पठ्यते चेत् तत्र अध्ययनविधिः आगच्छति, स्वाध्यायोऽध्येतव्यः इति। इदानीं च अधीतः एव स्वाध्यायः। तर्हि अध्ययनविधिं ज्ञात्वा इदानीं सः को प्रवर्तेत? तस्य प्रवृत्तिरेव न स्यात्। अतः अध्ययने प्रवृत्त्यर्थं प्रवर्तकः विधिः ज्ञातव्यः, स्वाध्यायोऽध्येतव्यः अध्ययनप्रवर्तकविधिः। अध्ययनप्रवर्तकः विधिः क्व अस्ति? वेदे अस्ति। तर्हि तस्य ज्ञानं कथं भवति? अध्ययने। अतः अधीते वेदे पश्चात् अध्ययनविध्यर्थज्ञानम् इति एकम्। किन्तु अध्ययनविध्यर्थज्ञाने सत्येव तया विद्या प्रेरितः अध्ययने प्रवर्तते। सर्वदा तथैव अस्ति खलु। विधिवाक्यम् अस्मान् बोधयति, तदनन्तरम् अस्माकं क्रियायां प्रवृत्तिः। तद्वत् अध्ययनविधिः अस्मान् अध्ययने प्रेरयति, तदनन्तरम् अध्ययने प्रवृत्तिः। तर्हि आदौ अध्ययनं तदनन्तरं ज्ञानं वा, अथवा आदौ ज्ञानं तदनन्तरम् अध्ययनम् इति अन्योन्याश्रयः भवति। ज्ञाने सति पश्चात् अध्ययने प्रवृत्तिः इति अन्योन्याश्रयः अस्ति। इति चेत् बाढम् तदुक्तरीत्या अन्योन्याश्रयः नास्ति इति न, किन्तु अस्य वारणम् अन्यथा क्रियते स्म। अत एव गुरुमतानुसारिणः आचार्यकर्तृक अध्यापनेन प्रवृत्तिं माणवक अध्ययनस्य महता प्रयासेन सम्पादयति। मम अध्ययने प्रवृत्तिः विधिना भवति। स्वाध्यायोऽध्येतव्यः इति विधिसूत्रेणैव साधनीयम् इति नास्ति। आचार्यस्य अध्यापने प्रवृत्तिर्भवति। उपनीयते शिष्यं वेदम् अध्यापयेत् सकल्पं सरहस्यम् आचार्यं चक्षुरेत्। आचार्यस्य यद् अध्यापनं तत् शिष्यस्य अध्ययनं विना नैव सिद्ध्यति। तदध्ययनार्थं किल अध्यापनं? तर्हि मया वेदः अध्येतव्यः इति शिष्यः कथम् अवगच्छति? मया अध्यापनीयः वेदः, स च अध्यापनं तव इति आचार्यकर्तृक अध्यापनेन शिष्यस्य अध्ययने प्रवृत्तिर्भवति। माणवकाध्ययनस्य प्रवृत्तिं महता प्रयासेन सम्पादयति गुरुमतानुसारिणः। प्रकाशात्मादेः मतान्तरानुसारिणस्तु अन्ये बोधयन्ति। यथा उपनीतस्य ब्रह्मचारिणः सन्ध्यावन्दनं कथं कर्तव्यम् इति न ज्ञायते। संध्यावन्दने विनियुक्ताः मन्त्राः अपि वेदे सन्ति, तेषां वेदभागानां सम्प्रति अध्ययनं तु नास्ति इति चेदपि संध्यावन्दनार्थम् अपेक्षितं मन्त्रभागं बोधयन्ति। अहरः सन्ध्याम् उपासीत इति विधिसूत्रात् तत्र सन्ध्यावन्दने प्रवृत्तिः विना तत्र
पिता वा गुरुः वा आचार्यो वा तत्र प्रेरयति इदं कुरु ब्रह्मचारिणा इदं कर्तव्यम् इति धर्मोपदेशं यथा कुर्वन्ति तेन अध्ययने प्रवृत्तिर्भविष्यति इति केचन वर्णयन्ति। मतान्तरानुसरणस्तु प्रकाशात्मादयः अध्ययनात् प्रागेव सन्ध्यावन्दनादिविधिज्ञानवत् सन्ध्यावन्दनादिविधिज्ञानम् अध्ययनात् प्रागेव ज्ञायते तत् कथं पित्रादिभ्यः पित्रादिभ्यः इदं सन्ध्यावन्दनविधिज्ञानम् एवम् अध्ययनविधिज्ञानमपि पित्रादिभ्यो भविष्यति इत्यतः अन्योन्याश्रितः अध्ययनविधिज्ञानम् अध्ययने कृते इति कर्म अधीते वेदे पश्चात् अध्ययन विध्यर्थज्ञानम् अध्ययविधेः ज्ञानं विधेः अर्थज्ञानम् अतः अध्ययनविधेः प्रागेव अध्ययनम् आगतं तर्हि तत् फलम् अध्ययनविधेः अध्ययनविधायकस्य वाक्यस्य वैयर्थ्यम् इत्युक्ते तथा नास्ति। अध्ययने प्रवृत्तिस्तावत् पित्राद्युपदेशेनैव भविष्यति पित्रादिभ्यः अध्ययनविधिज्ञानं करणीयम् यदि अध्यापन विधि प्रयुक्तिः यदि वा स्वविधि प्रयुक्तिः सर्वथा उपनीतैः अध्येतव्यः उपायः यथा भवतु अध्यापन विधिरस्ति हेतोः तदन्ततया मानवः स्वकीयम् अध्ययनं जानाति वा अथवा स्वविधि प्रयुक्तिः ब्रह्मचारिणा किं किं कर्तव्यम् इति ब्रह्मचारिविधिना एव अध्ययने तस्य प्रवृत्तिः इति वा भवतु उपनीतैः सर्वथापि अध्येतव्यः एव वेदः तस्य च अध्ययनस्य दृष्टार्थत्वम् अक्षरग्रहणान्तत्वं च पुरुषार्थानुशासने सूत्रितम् एवम् अवश्यं क्रियमाणं यदध्ययनं तस्य फलं किम् इति चेत् तस्य अध्ययनस्य अदृष्टं फलम् इति न वदामः दृष्टमेव फलम् इति तर्हि दृष्टफलव्यवस्थापनार्थम् अदृष्टं फलं वारणीयम् अतः आदौ अदृष्टं फलं कुतो न स्यादिति विचारं कृत्वा अदृष्टस्य अयुक्तत्वात् दृष्टं फलं साधयति तत्र क्रमे आदौ अदृष्टफलत्वम् अदृष्टफलाप्त्यर्थम् अध्ययनम् इत्यत्र पूर्वपक्षसूत्राणि सन्ति अदृष्टार्थात्वधीतिः विहितत्वात् अदृष्टम् अर्थः यस्य सा अदृष्टार्थः अधीतिः अध्ययनम् अधीतिः या अस्ति सा अदृष्टार्थः कुतः विहितत्वात् अध्ययनं कर्तव्यम् इति विधानमस्ति सर्वत्र इदम् अवगन्तव्यम् अनधिगतार्थकर्तृवेदः इति उच्यते खलु यदि दृष्टं फलमस्ति चेत् दृष्टफलस्य प्राप्त्यर्थम् उपायः यः अस्ति सोऽपि दृष्टः नाम लोके लोकतः एव सिद्धः भवेत् तदर्थं वेदस्य व्यापारः नास्ति तस्मिन् यत्र अदृष्टं फलं भवति तत्र अदृष्टेन फलेन सह कारणसम्बन्धः अस्माभिः साध्यसाधनभावः अस्माभिः ज्ञातुम् अशक्यः इत्यतः तत्र वेदः उपकारकः भवति इत्युच्यते उदाहरणार्थं भोजनादौ विद्यदर्शनात् किं भोक्तव्यम् इति चेदपि भोक्तव्यं न वा इत्यत्र भोक्तव्यम् इति विधिः न भवति बुभुक्षायां सत्यां सह भुङ्क्ते बुभुक्षायाः भवेत् न भुङ्क्ते अतः भोजने पुरुषस्य प्रवृत्त्यर्थं वाक्यमपेक्षते इति नास्ति स्वतः लोकतः सिद्धम् किमर्थं भोजने तृप्तिः या अस्ति सा दृष्टं फलं दृष्टफलाप्तये भोजनं कदा कर्तव्यम् इति सः जानाति तत्र तृप्त्यवाप्तये भोजनं कर्तव्यम् इति विधानं किमपि नापेक्षते किन्तु अध्ययनं तु कर्तव्यम् इति विधानं दृश्यते विधानम् अस्ति चेत् तस्य अदृष्टमेव फलं स्यात् दृष्टफलसाधने भोजनादौ विद्यदर्शनात् विहितम् अध्ययनम् अदृष्टार्थम् अवगन्तव्यम् विहितस्य अध्ययनस्य अदृष्टमेव फलम्
इति अवगन्तव्यम्। अदृष्टं फलम् इत्युच्यते, किन्तु अदृष्टं किं, कीदृश अदृष्टं फलं? तत्र अदृष्टफलबोधकतानि बोधकतया वाक्यानि न उपलभ्यन्ते खलु इति चेत् अदृष्टविशेषः न श्रुतः इति चेत् तत्र घृतकुल्याद्यतिदेशः स्वर्गकल्पनं वा? यदचोधीते पयसकुल्याः यद्यजूपुरुषेत्यस्य मधुनकुल्या इति ऋग्वेदस्य अध्ययनेन पठनेन तदीयाः पितरः घृतकुल्यां पयसकुल्यां मधुनकुल्यां प्राप्नुवन्ति, तत्र स्नानमाचरन्ति, तर्पणादिकं तस्मिन् लोके कुर्वन्ति इति अध्ययनफलं वर्णितम्। तदेव अध्ययनफलत्वेन स्वीकर्तुं शक्यते खलु। घृतकुल्यादि अतिदेशः, अतिदेशः इति किमर्थम् उच्यते इति चेत् अध्ययनं कीदृशम्? अहोरात्रम् अक्षरग्रहणार्थम् उच्यते वा, अथवा विहिते काले शुचिर्भूत्वा कस्यचित् मन्त्रभागस्य पारायणसदृशम् अध्ययनं वा? किमर्थम् इति चेत् यत् फलम् उक्तं घृतकुल्यादिः इति तत् अहोरात्रं क्रियमाणस्य अध्ययनस्य फलत्वेन उक्तं, किन्तु नित्यस्वाध्यायस्य ब्रह्मयज्ञस्य फलत्वेन तत् प्रतिपादितम्। तत् फलम् अत्र नागच्छति। स्वाध्यायोऽध्ययनं यः इत्यस्य इदं फलं नास्ति खलु चेत् अतः एव अतिदेष्टव्यम्। स्वाध्यायस्य इदं फलं भवति चेत् स्वाध्यायहेतुभूतस्य अक्षरग्रहणार्थम् अध्ययनस्य अहोरात्रं क्रियमाणस्य तत् फलं भवति इत्यतः घृतकुल्याद्यतिदेशः कर्तव्यः, फलत्वेन कल्पनीयं। स्वर्गो वा कल्पनीयः। ब्रह्मयज्ञजप अध्ययन अर्थवादं नित्याध्ययने अतिदिश्य। ब्रह्मयज्ञजपस्य जपाध्ययनस्य अर्थवादः अस्ति यजुचोदीते पेसकुल्या इति। तमर्थवादं नित्याध्ययने अतिदिश्य तत्रत्यं घृतकुल्यादिकं फलत्वेन कल्पनीयम् अदृष्टम्। अथवा रात्रिसत्रन्याये घृतकुल्यादिकं रात्रिसत्रन्यायेन फलत्वेन कल्पनीयम्। ये तु अर्थवाद अध्येशं नेच्छन्ति तैः विश्वजिन्यायेन स्वर्गः कल्पनीयः। विश्वजिता यद्यते इत्यत्र विश्वजिन्नामकस्य स्वर्गत्यागस्य फलं यत्र न श्रूयते तत्र स्वर्गसाधनत्वं सर्वेषां भवति इति हेतोः विश्वजितः अपि स्वर्गः फलम् इति यथा कल्प्यते तद्वत् अदृष्टफलार्थम् अध्ययनं तच्च अदृष्टं स्वर्गरूपमेव यत्र न दृश्यते इत्यतः अध्ययनस्य स्वर्गो वा फलं घृतकुल्यादि वा फलम् इति अदृष्टमेव फलम् इति कल्पनीयम्। किमर्थम् अदृष्टमेव फलत्वेन कल्पनीयं? दृष्टम् इति कल्पयितुं शक्यते। दृष्टं फलं किं सम्भवति? संस्कारः। नाम अध्ययनेन नित्याध्ययनेन सः मन्त्रभागः स्थिरः भवति, संस्कृतः भवति, दोषरहितः भवति, अपूर्वयुक्तः भवति। एवं या अक्षररूपा वेदराशिः तस्याः प्राप्तिः भवति, स्वाधीनता भवति। स्वश्रमेण अध्ययने कृते सः वेदभागः कंठस्थीकृतो भवति इत्यतः अक्षरप्राप्तिः फलमस्ति। अध्ययनेन किं लभ्यते? अयं मन्त्रः पठितो भवति, सिद्धो भवति इत्यतः संस्कारो वा प्राप्तिर्वा फलत्वेन कल्पयितुं शक्यः खलु इति चेत् अयुक्ते संस्कारप्राप्ति
दृष्टफलयोः संस्कारप्राप्त्योः सम्भवे कथम् अदृष्टकल्पना दृष्टे सम्भवति दृष्टकल्पनायाः अन्यायीत्वात् दृष्टमेव कल्प्यताम् चेत् अयुक्ते संस्कारप्राप्तिः दृष्टं चिन्तयितुं न शक्यते। किमर्थम्? भो इदं चिन्तनीयम्। संस्कृतः नित्यस्वाध्यायः क्वचित् यागे विनियुक्तः अस्ति वा? यागे अयं मन्त्रः पठनीयः इत्यस्ति। अपूर्वविशिष्टः मन्त्रः अध्ययनेन अध्ययनीकृतः मन्त्रः पठनीयः। अध्ययनीकरणं येन किं भवति? तत्र मन्त्रः पठनीयः इत्येव अस्ति। तत्र किम् अपूर्वविशिष्टः मन्त्रः पठनीयः इति अस्ति वा? तथा किमपि नास्ति। अतः संस्कृतस्वाध्यायस्य क्वचित् क्रतौ विनियोग अदर्शनात्। वेदस्य विनियोगः तत्रैव अस्ति। यागे तु ईदृशस्य वेदस्य विनियोगः इति किमपि नास्ति। मन्त्रः पठनीयः तत्र इत्येव अस्ति। अतः संस्कृतस्वाध्यायस्य विनियोगः नास्ति। अतः वेदस्य विनियोगः तत्र संस्कृतस्वाध्यायस्य अङ्गत्वं नास्ति इति हेतोः तत्फलत्वेन वक्तुं न शक्यते। अक्षरप्राप्तिः इति अस्ति खलु इत्येतत्। अक्षरप्राप्तिः इति पुरुषार्थः नास्ति। सः पठति, तस्य विनियोगे सति तस्य सौख्यं जायते, न केवलं पठनेन। इत्यतः प्राप्तेः स्वयम् अपुरुषार्थत्वात् अमृतार्थत्वात् च संस्कारस्य वा प्राप्तेः वा फलत्वं निर्णेतुं न शक्यते। किमर्थम्? साक्षात् फलत्व अभावे परम्परया फलजनकत्वम् अस्ति। कथम्? अर्थज्ञानं सम्पादनीयम् इति अस्ति। अर्थज्ञानार्थं ते मन्त्राः आदौ ज्ञातव्याः। मन्त्रज्ञाने तदनन्तरम् अर्थजिज्ञासा, अर्थजिज्ञासायाम् अर्थज्ञानम्, अर्थज्ञाने अस्ति फलप्राप्तिः विनियोगः इति अस्ति। तर्हि अर्थप्रवृत्त्यर्थम् अध्ययनम् अपेक्षते। अध्ययनस्य फलं किमस्ति चेत् अक्षरप्राप्तिः। अक्षरप्राप्तेः किं फलम्? अक्षरप्राप्त्यनन्तरं सः अर्थज्ञाने प्रवर्तते। इत्यतः अर्थज्ञानार्थतया स्वाध्यायप्राप्तिः फलमस्तु। दृष्टं फलम् इति चेत् स्वाध्यायप्राप्तिः अर्थप्रविधिहेतुतया पुरुषार्थः इत्याशङ्क्य विषनिर्हरणादिकार्यविनियुक्तमन्त्रवत् अध्ययनान्नतया विनियुक्तानां ज्योतिष्ठोमादिवाक्यानां न स्वार्थे प्रामाण्यते। एवं चिन्तनीयं। कश्चित् मन्त्रः विषनिर्हरणार्थः, तत्कार्यं तेन मन्त्रेण जायते इति चेत् विषनिर्हरणं कदा जायते? कार्यकाले समागते मन्त्रपठनेन, मन्त्रस्य विनियोगेन विषयनिवृत्तिः भवति इति चेत् तदा तत्र ध्यानं दीयते। तदतिरिक्तकाले तस्य अध्ययने वा आदरः न भवति। तद्वत् यागे विनियोगः अस्ति चेत् प्रयोगकालात् भिन्नः यः कालः, ततः पूर्वतनः यः, नाम सम्पादनीयं फलं विनियोगः कर्तव्यः, उच्चारणं कर्तव्यं चेत् तदानीं सः ग्रन्थः पठनीयः, वक्तव्यः। सम्पूर्णस्य अध्ययनम् आदौ कुर्यात् किमर्थम्? तत्र प्रवृत्तिर्न स्यात्। यथा विषनिर्हरणादिकार्यनियुक्तमन्त्रस्य अन्याङ्गतया अन्यकार्याङ्गतया तादृशकार्यस्य अभावे अपरोक्तकृतं भवति। एवम् अध्ययन अङ्गतया विनियुक्तानां ज्योतिष्ठोमादिवाक्यानां च न स्वार्थे प्रामाण्यम्। अन्याङ्गनार्थप्रमापकम्। यतः यत् अन्यस्य अङ्गं भवति तत् अर्थप्रमापकं न भवति।
अध्ययनविधायकं वाक्यं तु स्वार्थविहित अध्ययनस्य अङ्गम् इति कृत्वा स्वार्थ्यम्। इतः अङ्गाङ्गिभावेन प्रामाण्यं निश्चीयते। तं विचारं वयं श्वः चिन्तयिष्यामः। पूर्वपक्षसूत्राणि अन्तिमसूत्रद्वयमस्ति अनुध्ययनवाक्यम् अनन्याङ्गं सत्त्वकरणपरिणामः इति। तयोः अध्ययनं तदनु दृष्टफलसाधनविचारस्य श्वः चिन्तयिष्यामः। यस्य निःश्वसितं वेदाः यो वेदेभ्यो किरञ्जन्ति निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते